प्रजापतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् वायुर्व्यवात् तस्मात् यवादिवी अवात् तस्मात् वायव्यायत् यदिमे गर्भम् मे गर्भमदधातान् तस्मात् या वा पृथिव्या पृथिव्यायत् पृथिव्या वा पृथिव्या सोमः प्राजनयत् जनयदग्निः अग्निरग्रसत सोमीयायत् अग्निशोमीयेत्यग्नि सोमीयायनयोः अवदत् तस्मात् सारस्वती प्रजापतिरग्ने प्रजापतिरिति प्रजापतिः अग्नेरधीक्रीणात् तस्मात् क्रीणादिनिः अक्रीणात् प्राजापत्येति प्राजापत्या एषा सर्वदेवत्यायत् सर्वदेवत्येति सर्वा देवत्या दजावशा वायव्यामालभेता भूतिकामः भूतिकामो वायुः भूतिकाम इति भूतिकामः वायुर्वै क्षेपिष्ठा देवता वायुमेव देवस्वेन भागधेयेनेति भागाधेयेन उपधावति सः एवं भूतिम् गमयति पृथिव्या पृथिव्यामिति पृथिव्या आलभेता कृशमानः प्रतिष्ठाकामः प्रतिष्ठाकामो दिवः प्रतिष्ठाकाम इति प्रतिष्ठाकामः दिव एवास्मै पर्जन्यः वर्षति यस्यामोषधयः ओषधयो रोहन्ति समर्थुकमस्य समर्थुकमिति समर्थुकम् अस्य सस्यं भवति सोमीयामित्यग्नि सोमीया आलभेता कामयेतान्नवानन्नादः अन्नवानित्यन्नाद इत्यन्ना अदः यज्ञिना अन्नमवरुन्धे सोमेनान्नाद्
अद्यम् अन्नाद्यमन्नवान् अन्नाद्यमित्यन्न अद्यम् अन्नवानेव अन्नवानित्यन्नवानो देवान्नादः अन्नादो भवति अन्नाद इत्यन्न अदः भवति सारस्वती सरस्वती मालभेत लभेतयः ईश्वरः ईश्वरो वाचः वाचो वदितो सन्नवाचम् वाचन्न वाग्वै सरस्वती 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 सरस्वतीमेव स्वेन भागधेयेन भागधेयेनोपाधेयेनेति भागाधेयेन उपधावति देवास्मिन् अस्मिनुवाचम् वाचम् दधाति प्राजापत्या प्राजापत्यामिति प्राजापत्या लभेतयः अनभिजितमभिजितमित्यनभिजितम् अभिजयेयम् जयेयमिति प्रजापतिः सर्वाः प्रजापतिरिति प्रजापतिः सर्वा देवताः देवताभिः अनभिजितमित्यनभिजितम् अभिजयति जयति वायव्ययोपाकरोति उपाकरोति वायोः आकरोतीत्युपा आकरोति वायो देवा देवैनामवरुद्ध्या वरुध्येत्यवरुद्ध्या लभते आकूत्यै आकूत्यै त्वा आकूत्या इत्याकूत्यै कामाय त्वा वेदीयाः यथा यजोः यजुरेव यजुरिति यथा यजोः एवैतत् किक्किटाकारम् किक्किटाकारम् जुहोति किक्किटाकारमिति किक्किटाकारम् जुहोति किक्किटाकारेण किक्किटाकारेण वै किक्किटाकारेणेति किक्किटाकारेण ग्राम्याः पशवः रमन्ते प्रारण्याः पतन्ति यत् किक्किटाकारम् जुहोति किक्किटाकारमिति किक्किटाकारम् जुहोति ग्राम्याणाम् पशूनाम् धृत्यै पर्यग्नौ क्रियमाणे पर्यग्नाविधि परि अग्नौ क्रियमाणे जुहोति जीवन्तीमेव सुवर्गम् लोकम् सुवर्गमिति सुभागम् लोकम् गमयति बन्धुरीया वशिनी वशासीति देवत्रैव देवत्रेति देवत्रा गमयति सत्याः सन्तो यजमानस्य कामाः इति एष वै कामः कामो यजमानस्य यतो उदृचम् गच्छति ऋचम् गच्छति तस्मादेवम् एवमाह रयिष्ठेति रयिष्ठा लोकेषु
प्रतिष्ठापयति स्थापयति दिवि बृहत् स्वर्गे स्वर्ग एव स्वर्ग इति सुवर्गे एवास्मै लोके ज्योतिः ज्योतिर्दधाति तन्तुम् तन्वन्वजसः भानो भानुमनो अन्वीति अस्मै लोकान् ज्योतिष्मतः करोति अनुल्बणम् वयता यदेव यज्ञे उल्बणम् क्रियते तस्यैवैषा शान्तिः शान्तिर्मनोः भवजनया नैव्यञ्जनम् जनमिति मानव्यः मानव्यो वै प्रजास्ताः इति प्रजाः आद्याः कुरुते मनसः मनसो हविः असीति स्वगाकृत्यै स्वगाकृत्या इति स्वगाकृत्यै गात्राणान्ते गात्रभाजः प्रभाजो भूयास्मात् प्रभाज इति गात्रा भाजः आशिषम् आशिषमेव आशिषमित्याशिषम् एवैता आशास्ते तस्यैवै एतस्याः एकमेव देवयजन यजनमित्यदेव यजनम् यदा लब्धायामभ्रः लब्धायामभ्रो भवति यदा लब्धायामभ्रः लब्धायामित्या लब्धायाभ्रस्यादप्सो सुवासित्यपोसो प्रवेशयेत् सर्वा प्रवेशयेदिति प्रवेशयेत् सर्वाम्बा प्राश्नीयाश्नीयाद्यप्सो प्रवेशयेत् इत्यपोसो प्रवेशयेदिति प्रवेशयेत् कुर्यात् समिति यज्ञा कुर्यात् सर्वामेव प्राश्नीयाश्नीयादिन्द्रियम् इन्द्रियमेव एवात्मन् धत्ते सा वै एषा त्रयाणामेव एवावरुद्धा संवत्सरसदः रुद्धेत्यवरुद्धा संवत्सरसदः सहस्रयाजिनः संवत्सरसद इति संवत्सरा सदः सहस्रयाजिनो गृहमेधिनः सहस्रयाजिन इति सहस्रायाजिनः गृहमेधिनस्ते गृहमेधिन इति गृहमेधिनः एवैतया यजेरन्तेषामेव एवैषा शाप्ताप्तेत्याप्ता आकोतमित्याकोतम् आकोतिरित्याकोतिः विज्ञातम् च विज्ञातमिति विज्ञातम् च विज्ञानम् विज्ञानम् च विज्ञानमिति विज्ञानम् समनः
वनश्च चत्वरीश्च सदर्शः पूर्णमासः पूर्णमास इति पूर्णमासः बृहच्च बृहन्तरम् च रथं तरं प्रजापतिरिति प्रजापतिः जयानिन्द्राय वृष्णे प्रायच्छदुग्रः प्रतनाज्येषु तस्मै विषः समनमन्त सर्वाः उग्रः हि हव्यः देवासुराः संयत्ताः देवासुरा इति देवा असुराः संयत्ता इति संयत्ताः इन्द्रः प्रजापतिमिति प्रजापतिम् उपाधावत् तस्मै एतान् जयान् प्रायच्छत्ताः वै देवासुरान् जयन् जयानां जयत्वं स्पर्धमानेन स्पर्धमानेनैते होतव्या जयति पृतनामिति भूतानामधिपतिः सः अधिपतिरित्यधिपतिः समावतो इन्द्रः ज्येष्ठानां यमः पृथिव्या वायुः वायुरन्तरिक्षस्य सूर्यः सूर्यो दिवः चन्द्रमाः नक्षत्राणां बृहस्पतिर्ब्रह्मणः मित्रः सत्यानां वरुणः समुद्रः अन्नको साम्राज्यानामधिपति साम्राज्यानामिति साम्राज्यानाधिपतीत्यधिपति सोमः सोम ओषधीनागुं सविता प्रसवानागुं रुद्रः मिति प्रसवानां पशूनां त्वष्टा रूपाणां विष्णुः पर्वतानां मरुतः गणानामधिपतयः अधिपतय इत्यधिपतयः वन्तु पितरः पितामहः परे तदास्ततामः अस्मिन् ब्रह्मन्नस्मिन् क्षत्रे आशिष्यस्यां पुरोधायामस्मिन् पुरः धायास्मिन् कर्मन्नस्यां देवहूत्यामिति देवाहूत्या वै यज्ञे कुर्वता तत् सुरा कुर्व
तनुर्वतते देवा एतानक्षातानान् पश्यन् अभ्यातानानित्यभि पश्यन्तानभ्यातन्वत यतो अभ्यातन्वदेत्यभि आतन्वता देवानां कर्म कर्मासीदाभ्यत तत् तद्यत् सुराणार्ध्यतार्ध्यतयेन कर्मणेत्सेत् तत्र होतव्याः रुद्धोति तेन कर्मणा यद्विश्वे देवाः समभरन् तस्मात् समभरन्निति अभरन् अस्मादभ्यादानाः वैश्वदेवाः इत्यभि आदाना वैश्वदेवायतो वैश्वदेवा इति वैश्वदेवाः प्रजापतिर्जयान् प्रजापतिः जयान् प्रायच्छत् तस्मात् जयाः प्राजापत्याः प्राजापत्या इति प्राजापत्याः राष्ट्रभृद्भिरिति राष्ट्रभृतोभिः राष्ट्रभृतामिति राष्ट्रभृत्वन्ते राष्ट्रभृत्वमिति राष्ट्रभृतोत्वं ते देवाः आतानैरभ्यातन्वत जयैरभ्येत्यभि आतन्वता जयैरजयन् राष्ट्रभृद्भिः राष्ट्रभृद्भिरिति राष्ट्रभृद्भिः राष्ट्रमाददतयत् देवाः अभ्यातानैरसुरानैरित्यभि असुरानभ्यातन्वता अभ्यातन्वतेत्यभि आतन्वता अभ्यातानामित्यभि आतानात्वं यत् अभ्यातानत्वमित्यभ्यातानात्वं यज्जयैरजयन् जयानां जयत्वं यत् जयत्वमिति जयात्वं राष्ट्रभृद्भिरिति राष्ट्रभृतोभिः राष्ट्रभृत्वं राष्ट्रभृतामिति राष्ट्रभृत्वं ततः राष्ट्रभृत्वमिति राष्ट्रभृतोत्वं ततो देवाः परासुरायः भ्रातृव्यवान् भ्रातृव्यवानिति भ्रातृव्यवान् सः अभ्यातानैरित्यभि आतानैरेव भ्रातृव्यानभ्यातनुते अभ्यातनुत इत्यभि आतनुते जयति राष्ट्रभृद्भिः राष्ट्रभृद्भिरिति राष्ट्रभृतोभिः आदत्ते भवति भवत्यात्मना भ्रातृव्यो भव
भवति अताषाढृतधामा भाग्निः धामेत्युता धामा गन्धर्वः गन्धर्वस्तस्य औषधयः ओषधयोऽप्सरसः सरस ऊर्जः ऊर्जो नाम स इदं ब्रह्मा क्षत्रं पातु पातुता इदं ब्रह्मा क्षत्रं पान्तु तस्मै स्वाहा ताभ्यः स्वाहा संहितः संहितो विश्वसामा इति संहितः विश्वसामा सूर्यः विश्वसामेति विश्वासामा सूर्यो गन्धर्वः गन्धर्वस्तस्य तस्य मरीचयः सरसः सरस आयुवः आयुवः सुषुम्नः आयुव इत्यायुवः सूर्यरश्मिः सुम्न इति सुम्नः सूर्यरश्मिश्चन्द्रमाः सूर्यरश्मिरिति सूर्यरश्मिः चन्द्रमा गन्धर्वः गन्धर्वस्तस्य नक्षत्राणि नक्षत्राण्यप्सरसः सरसो भेकुरयः भेकुरयो भुज्युः भुज्युः सुपर्णः सुपर्णो यज्ञः सुपर्णः यज्ञो गन्धर्वः गन्धर्वस्तस्य दक्षिणा सरसः सरसस्तवा प्रजापतिः प्रजापतिर्विश्वकर्मा प्रजापतिरिति प्रजापतिः विश्वकर्मा मनः विश्वकर्मेति विश्वकर्मा मनो गन्धर्वः गन्धर्वस्तस्य सामानि सामान्यप्सरसः सामानीत्युर्ग सामानि सरसो वह्नयः वह्नय इशिरः शिरो विश्वव्यजाः विश्वव्यजा वातः विश्वव्यजा इति विश्वव्यजाः वातो गन्धर्वः गन्धर्वस्तस्य स्यापः आपोऽप्सरसः सरसो मुदा भुवनस्य भुवनस्य पते यस्य यस्य ते उपरि उपरि गृहा इह च चेति च स्वाज्यानि अज्यानि गुम्रायः रायस्पोषं पोषकं सुवीर्यम् सुवीर्यगो संवत्सरेणा सुवीर्यमिति सुवीर्यम् संवत्सरेणागस्वस्तिं संवत्सरेणामिति संवत्सरेणाम् स्वस्तिमिति स्वस्तिं परमेष्ठ्यधिपतिः अधिपतिर्मृत्युः अधिपतिरित्यधिपतिः मृत्युर्गन्धर्वः गन्धर्वस्तस्य विश्वमप्सरसः सरसो भुवः सुक्षितिः क्षितिः सुभूतिः सुक्षितिः सुभूतिर्भद्रकृत् सुभूतिरिति सुभूतिः भद्रकृत् सुवर्वान् सुवर्वान् पर्जन्यः सुवर्वानिति सुवः वान् पर्जन्यो गन्धर्वः गन्धर्वस्तस्य विद्युतः विद्युदोऽप्सरसः विद्युत इति विद्युतः सरसो रुचः रुचो दूरेः दूरे हेतिरमृडयः दूरे हेतिरिति दूरे अमृडयो मृत्युः मृत्युर्गन्धर्वः गन्धर्वस्तस्य प्रजा अप्सरसः प्रजा इति प्राजा सरसो भीरुवः भीरुवश्चारुः कृपणकाशी कृपणकाशी कामः कृपणकाशीति कृपणकाशी कामो गन्धर्वः गन्धर्वस्तस्य स्याधयः आधयोऽप्सरसः आधय इत्याधयः सरसः शोचयन्ति शोचयन्तीर्नाम तामसः स इदं ब्रह्मा क्षत्रं पातु पातुता इदं ब्रह्मा क्षत्रं पान्तु तस्मै तस्मै स्वाहा ताभ्यः स्वाहा सः सरः भुवनस्य पते यस्य ते उपरि गृहा इह च चेति
च ब्रह्मणे ब्रह्मणेऽस्मै अस्मै क्षत्राय महि शर्मा यच्छ यच्छेति यच्छा राष्ट्रकामाय होतव्याः राष्ट्रकामायेति राष्ट्रकामाय होतव्या राष्ट्रम् राष्ट्रं वै राष्ट्रभृतः राष्ट्रभृतो राष्ट्रेण राष्ट्रभृत इति राष्ट्रभृतः राष्ट्रेणैव देवास्मै अस्मै राष्ट्रम् राष्ट्रमवरुन्धे राष्ट्रम् राष्ट्रमेव भवति भवत्यात्मने आत्मने होतव्याः होतव्या राष्ट्रम् राष्ट्रम् वै राष्ट्रभृतः राष्ट्रभृतो राष्ट्रम् राष्ट्रभृत इति राष्ट्रभृतः राष्ट्रम् प्रजा राष्ट्रम् प्रजेति प्रजा राष्ट्रम् पशवः राष्ट्रम् राष्ट्रं यत् श्रेष्ठः श्रेष्ठो भवति भवति राष्ट्रेण राष्ट्रेणैव एव राष्ट्रम् राष्ट्रमवरुन्धे वसिष्ठः श्रेष्ठः समानानाम् भवति भवति ग्रामकामाय ग्रामकामाय होतव्याः ग्रामकामायेति ग्रामकामाय होतव्या राष्ट्रम् राष्ट्रम् वै राष्ट्रभृतः राष्ट्रभृतो राष्ट्रम् राष्ट्रभृत इति राष्ट्रभृतः राष्ट्रकं स जाताः जाता राष्ट्रेण जाता इति सा जाताः राष्ट्रेणैव अस्मै अस्मै राष्ट्रम् राष्ट्रकं स जाताः जाता नव जातानिति सा जाता अवरुन्धे ग्रामी ग्राम्येव भवति भवत्यधिदेवने देवने जुहोति अधिदेवन इत्यधिदेवने जुहोत्यधिदेवने अधिदेवन एव अधिदेवन इत्यधिदेवने एवास्मै जाता जाता नव जातानिति सा जाता अवरुन्धे तेनमवरुद्धाः अवरुद्धा उपवरुद्धा इत्यवरुद्धाः उपतिष्ठन्ते रथमुखे रथमुख ओजस्कामस्य मुखे ओजस्कामस्य होतव्याः कामस्येत्योजः कामस्य होतव्या ओजः वै राष्ट्रभृतः राष्ट्रभृत ओजः राष्ट्रभृत इति राष्ट्रभृतः ओजो रथः ओजसा ओजसैव एवास्मै अस्मा ओजः ओजो वा अवरुन्धे ओजस्वी ओजस्येव एव भवति भवति यः राष्ट्रादपभूतः राष्ट्रादपभूतस्य भूत इत्यवभूतः तस्मै होतव्याः होतव्या यावन्तः यावन्तोऽस्य रथाः स्युः स्युस्तान् ब्रूयाद्युम्भमिति राष्ट्रम् राष्ट्रमेव एवास्मै अस्मै युनक्ति युनक्त्याहुतयः आहुतयो वै आहुतय इत्याहुतयः एतस्य यस्य राष्ट्रम् राष्ट्रम् न कल्पते स्वरथस्य रथस्य दक्षिणम् स्वरथस्येति स्वरथस्य दक्षिणम् चक्रम् प्रवृह्य नाडी प्रवृह्येति प्रवृह्य नाडीमभिजुहुयादाहुतिरेव आहुतिरित्याहुतिः एवास्य कल्पयति कल्पमाना राष्ट्रमनुकल्पते संग्रामे संयत्ते ग्राम इति संग्रामे संयत्ते होतव्याः इति संयत्ते
राष्ट्रम् राष्ट्रं वै राष्ट्रभृतः राष्ट्रभृतो राष्ट्रे राष्ट्रभृत इति राष्ट्रभृतः राष्ट्रे खलु वै एते व्यायच्छन्ते यायच्छन्ते ये यायच्छन्त इति वि आयच्छन्ते संग्रामगो संयन्ति संग्राममिति संग्रामं संयन्ति यस्य संयन्तीति संयन्ति यस्य पूर्वस्य जुह्वति सः एव भवति जयति तं संग्रामं मान्धुकः संग्राममिति संग्रामं मान्धुक इध्वः अहिर्बुद्धियः प्रथमाननेति श्रेष्ठो देवानामुतमानुषाणाम् तं ब्राह्मणा सोम्यासः प्रोष्ठपदासो अभिरक्षन्ति सर्वे चत्वार एकमभिकर्म देवाः प्रोष्ठपदास इति यान् वदन्ति ते बुद्धियं परिषद्यग्स्तुवन्तः अहिगुं रक्षन्ति नमसोपसद्या श्रियकान्ताय कल्याणनिधये निधयेत्थिना